इसको। हाँ। सर्वेभ्यो नमो नमः। अस्य सत्रस्य अध्यक्षः अस्मद्गुरुवर्यः प्रोफेसर वीर सागर जैन महोदयः समुपस्थिताः न सन्ति अस्मिन् समये ते मध्ये आगच्छन्ति। जानन्ति नूनं भवन्तो यत् एकदिवसात्मिकायाः अस्याः संगोष्ठ्याः इदं पञ्चमं सत्रं वर्तते। अत्रापि पत्रप्रोस्तोताः सन्ति अस्मद्गुरुवर्यः प्रोफेसर अनेकान्त जैन महाभागाः। अनेकान्त जैन महाभागाः जैनशास्त्रे कृतभूरि परिश्रमः अधिकारिणो विद्वांसः सन्ति। अतः तान् नूनः पञ्चराजितान् आप्यवयं सुखां कृतकृत्यः धन्याश्च। अहम् अत्र अनेकान्त जैन महाभागानाम् आह्वयामि। ते पत्र प्रस्तुतुम् आकारयामि। प्रोफेसर अनेकान्त जैन महाभागा। अनंत धर्मणस्तत्त्वं पश्यन्ति प्रत्यगात्मनः अनेकान्तमयी मूर्ति नित्यमेव प्रकाश्यताम्। धम्मो मंगलमुक्केट्टम् अहिंसा संयमोतवो देवावीतं नमस्सन्ति जस्य धम्बे सयामणो जस्य धम्बे सयामणो। परम आदरणीयः अध्यक्ष महाभागाः प्रोफेसर वीर सागर जैन महाभागाः, दर्शन संकाय प्रमुखाः परमादरणीयाः आचार्यवर्याः प्रोफेसर हरेराम त्रिपाठी महाभागाः, अत्र सत्र संयोजकः विभागाध्यक्षः आचार्यः कुलदीप कुमारः तथा च सर्वे विद्वांसः। जैन धर्मस्य चतुर्विंशतितम अंतिम तीर्थंकराः भगवतो महावीराः सर्वज्ञाः आसन्। ते सामान्यजनानां कृते प्राकृतभाषायां तत्त्वज्ञानं प्रदत्तवन्तः। यतो हि दर्शनस्य उपयोगिता सर्वजीवकल्याणाय भवति। अतः ते प्रवचनस्य भाषा जनभाषा स्वीकृतवन्तः। अतः भारतीय दर्शनस्य संपूर्णज्ञानाय प्राकृतभाषायाः ज्ञानमपि अनिवार्यम्। अद्य संगोष्ठ्यां मम विशेषविषयः अस्ति प्राकृत जैनागम ज्ञान परंपरा। प्राकृत भाषा निबद्ध जैनागम साहित्या विशालाः। अद्य प्रामुख्येन अर्धमागधी शौरसेनी प्राकृत भाषयो समुपलब्धाः सन्ति। एषा आगम साहित्या क्रमशः श्वेतांबर दिगंबर परंपरयोः प्राप्तः। द्वादशांगागमानां दृष्टिवादांगस्य द्वादशांग आगमानां चतुर्दश पूर्वागम शास्त्राणां च विस्तृत विषय परिचयो विवरणं चापि प्राचीन ग्रंथेषु सम्मिलति। अतः अत्र किंचित् अहं प्रस्तूयते। गोमट्टसार जीवकाण्ड एक प्राकृत भाषायाः प्रमुख आगम ग्रन्थमस्ति। तस्मिन् आचार्य नेमिचंद सिद्धांत चक्रवर्तिना लिखितं पण्णं वणिज्याभावा अनंत भावोदु अणभिलप्पाणं पण्णवणिज्याणं पुण अनंत भागो शुद्धनिबद्धो। अनभिलप्य पदार्थानाम् अनंतं भाग प्रमाणः प्रज्ञापनीय पदार्थाः भवन्ति। प्रज्ञापनीय पदार्थानाम् अनंततम भाग प्रमाणा श्रुतेषु निबद्धाः। अर्थात
केवल ज्ञानेन ये ज्ञायन्ते ते पदार्था अनंता अनंता किंतु वचनेन तान निरूपणम अशक्यम। वचनेन निरूप्यन्ते ते पदार्थानाम अनंततम भाग प्रमाण प्रज्ञापनीय भावा सन्ति। यावन्तः प्रज्ञापनीय पदार्थाः तेषाम् अनंत भागाः श्रुतेषु निबद्धाः भवन्ति। बुद्ध्यादि रिद्धियादि गणधरैः अरहंत सर्वज्ञ रूप हिमालयात् प्रादुर्भूत वचनात्मक गंगायाः अर्थरूप निर्मल जलेन प्रक्षालितम् अंतःकरणं तेन सकलं श्रुतं ग्रंथरूपेण निबद्धं कृत्वा भव्यात्मानाम् अनुपमम् उपकारं कृतम्। प्राकृत भाषायाम् उल्लेखम् अस्ति केवलडाण दिवायर। अत्र अद्य वयं भारतीय ज्ञान परंपरायाम् इति विषय ज्ञान परंपरा इति विषयोपरि चर्चा कुर्मः। केवल ज्ञानात्मक भासमान सूर्यवद अरहंत सर्वज्ञ देवरूप हिमालयात् निष्कासित वचनात्मक गंगायाः अर्थजलेन प्रक्षालितांतकरणैः बुद्ध्यादि रिद्धिधारी गणधरैः जिन वचन मौक्तिकानां श्रुतमाला ग्रंथिता सकल श्रुतानाम् अक्षराः एकम अष्ट चतुः चतुः षट् सप्त चतु चतु शून्य सप्त त्रि सप्त शून्य नव पंच पंच एकम षट् एक पंच विंशाक प्रमाणः भवन्ति। अयमस्ति ज्ञान परंपरा, भारतीय ज्ञान परंपरा। ये अपनुरुक्तक्षराः श्रुतस्य सन्ति। मूलवर्णराशौ मध्यमपदस्य अक्षराः अपि एकम षट् त्रि चतु अष्ट त्रि शून्य सप्त अष्ट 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 इत्यनेन विभागेन लब्धः। श्रुतस्य अप्रविष्ट संज्ञासा शेषाक्षराः अंगभायाः कथ्यन्ते। आचार्य अक्लंक देवेनापि भणितम् आरातीयाचार्य कृतार्थ प्रत्यासन्न रूपं बाह्यम्। आरातीयाचार्य कृतांगा अर्थाधारेण रचिता अबाह्याः श्रुतार्थज्ञ गणधर देवस्य शिष्य प्रशिष्य ही कालदोषात् अल्पायु बुद्धिधारी प्राणिनाम अनुग्रहाय अंगानाम आधारेण विरचिता संक्षिप्त ग्रंथा अंगबाह्या इति अस्ति भेदः। तत्र अंग प्रविष्टाः अंग बाह्या इति श्रुत ज्ञानस्य द्वौ भेदौ स्तः। दिगंबर विचार परंपरानुसारेण वर्तमाने एकादशांगानां चतुर्दश पूर्वाणि च नोपलब्धाः विस्मृताः। यावन्तः उपलब्धाः श्रुता ते स अबाह्याः ते अस्माकं कृते पूजनीयाः वन्दनीयाः मननीयाः चिन्तनीयाश्च। यतः श्रुतज्ञानं स्वपरोपकारं ज्ञानं श्रुतज्ञानस्य माहात्म्यं प्रतिपादनं कथितं। सुध केवलं चडाणं दोण्णिवि सरिता सरिसापि हान्ति बोहादो सुदणाणं तु परोक्षम् पच्चखम केवलम डाणम इति गोमट्टसार ग्रंथे आचार्य नेमिचंद्र उक्तम्। ज्ञानापेक्षया श्रुतज्ञानवदेव केवल ज्ञानम् किंतु विशिष्यते यत् श्रुतज्ञानं परोक्षं केवल ज्ञानं प्रत्यक्षं च। यथा श्रुतज्ञानं द्रव्यपर्यायान् विजानाति तथा केवल ज्ञानमपि सकल द्रव्यपर्यायान् परिच्छिनत्ति। केवलं विशेषो यत् केवल ज्ञानं निरावरणेन अखिल पदार्थानां संपूर्ण गुण पर्यायान् विशद रूपेण अवगच्छति। श्रुत ज्ञानं तु आवरण युक्तत्वात् अविशद रूपेण जानाति। सम्यक दृष्टि निखिल द्वादशंगानां श्रद्धां निर्दोष रूपेण करोति। अयमस्ति सम्यक दृष्टि मनुष्यस्य लक्षणम्। यदि एकाक्षरस्यापि श्रद्धा न कुर्यात्, शृणोतु, यदि एकाक्षरस्यापि श्रद्धा न कुर्यात् तथा सकल श्रुतस्य श्रद्धा कुर्यात् तथापि सम्यक्तं दूषितं भवति। अप्रविष्ट श्रुताचारादयो द्वादशांग रूपेण विद्यन्ते। द्वादशांगानां नामानि वर्णितस्य विषयश्च अहं संक्षिप्त रूपेण अत्र प्रस्तुतं करोमि। प्रथमम् अस्ति आचारांगः। आचारांगे अष्टवेद शुद्धि पंच समितिः त्रिगुप्तिश्चेति श्रवणचर्या प्रतिपादिता। तेषु पदानां संख्या 18,000 सन्ति।
द्वितीयमस्ति सूत्रकृतांगम आगमेस्मिन् ज्ञान विनय प्रज्ञापना कल्प्याकल्प्य छेदोपस्थापनादि व्यवहार धर्मस्य क्रिया निरूपिता। अत्र अपि बहुसहस्रा पदानि विलसन्ति। तृतीयमस्ति स्थानांगम अस्मिन् अर्थानाम् एकैकः द्विद्विश्चेति नैकाश्रयरूपेण पदार्थानां कथनं भवति। अत्रापि पदसंख्या बहुसहस्राणि भवन्ति। तत्र संख्या निश्चितानि बहुसहस्राणि। तत्र शास्त्रेषु संख्या अपि मिलति। चतुर्थमस्ति समवायाङ्गम समवाय सर्वपदार्थानां समानत्वरूपेण समवायो विचरति। स समवायो द्रव्यक्षेत्रकाल भावापेक्षया चतुर्विधः क्रियते। यथा धर्माधर्म लोकाकाशैक जीवानां समान रूपेणा संख्यात प्रदेशत्वात् तान् द्रव्य रूप समवायो निगद्यते। जम्बूद्वीपः सर्वार्थ सिद्धि अप्रतिष्ठान नरकः नंदीश्वर द्वीपस्य वापिका चेति 1,00,000 योजन प्रमाण विस्तीर्णम अतस्ते क्षेत्रापेक्षया समवायः। उत्सर्पणी अवसर्पणी कालौ 10 कोड़ा कोड़ी प्रमाणौ अतस्तौ काल दृष्ट्या समवायः। छायिक सम्यक्त्वं केवल ज्ञानम केवल दर्शनम यथाख्यात चारित्रम चेति अनंत विशुद्ध रूपत्वात् भावापेक्षया समवायः। अत्रापि बहुसहस्राणि पदानि विराजन्ते। पंचमस्ति व्याख्या प्रज्ञप्ति अस्मिन् जीवोऽस्ति वा नास्ति वा इति षष्ठसहस्र प्रश्नानाम् उत्तरं निरूपितम्। चमत्कारः विद्यते अस्मिन् ग्रन्थे। अत्रापि पदसंख्या सहस्राणि बहुसहस्राणि। षष्ठमस्ति ज्ञातृधर्म कथांगः अस्मिन् नैकानामाख्योपाख्यानां वर्णनम् अस्ति। अत्रापि बहुसहस्राणि पदानि। उपासकाध्ययनांगम सप्तमस्ति। अत्र श्रावक धर्मस्य विशेष रूपेण विवेचनं कृतम्। अत्रापि बहुसंख्या रूपेण पदसंख्या तत्र सहस्राः संख्या विद्यन्ते। अष्टमस्ति अंतःकृत दशांग संसारस्य अंतो येन कृतः सो अंतकृतः इति। यथा वर्धमान तीर्थंकरस्य धर्मतीर्थे बहवः मुनिवराः तस्मिन् काले आसन्, किन्तु 10 मुनिवराणां घोरोपसर्गं सहित्वा सकल कर्माणि विनश्य अंतःकृत केवलेन अभवन्। तेषां नामानि अपि विद्यन्ते। तथैव ऋषभादि 23 तीर्थंकराणां कालेपि 10 मुनिराजा परिशः जयम् अर्थात कष्टसहनं परिशः जयं कृत्वा अंतःकृत केवलिनो बभूवुः। तेषां 10 साधुवराणां विवरणम् अत्र वर्तते अस्मिन् आगमे। सो अंतःकृत दशा इति अर्थः, अथवा अंतःकृतानां दशा अंतःकृत दशा। तत्र अर्हदाचारस्य विधि सिद्धान्तानाम् अंतिम विधश्च वर्णितौ। अस्मिन् पद संख्या अपि बहु। नवमस्ति अनुत्तरोपादिक दशा विजय वैजयंत जयंता पराजित सर्वार सिद्ध्या एते 5 अनुत्तराः। अनुत्तरेषु ये जायन्ते ते अनुत्तरोपपादिका कथ्यन्ते। भगवान महावीर काले ऋषिदास आदि एते मुनीश्वरा महोपसर्गं सहित्वा विजय वैजयंत जयंता पराजितो सर्वार सिद्धेषु उत्पद्यन्ते स्म इति वर्णनमस्ति तत्रैव। तथैव ऋषभादि 23 तीर्थंकराणां समये अन्ये 10 साधुवरा दारुणोपसर्गम् उढ्वा विधान धनुत्तरेषु जन्मलिन्तः सर्वेषां वर्णनं तत्र विद्यन्ते। दशमस्ति प्रश्न व्याकरणम् इति 10मम् आगमं नाम। अस्मिन् युक्तिनयै विविधानाम् आक्षेप विक्षेप रूप प्रश्नानाम् उत्तरं तथा अन्य वर्णनं विस्तृत रूपेण अस्ति। 11 अस्ति विपाक सूत्रम्। अस्मिन् अपि पुण्यपापयो विपाक विचारः वर्तते। 12तमम् अस्ति दृष्टिवादः। अत्र तस्मिन् काले प्रचलितानां कुवादि मतानां निरूपणपूर्वकं खण्डनं विद्यते। तथा च क्रियावादी अक्रियावादी अज्ञानवादी वैनयिक एते बहु तेषां विभागाः अपि बहु विद्यन्ते। संप्रदाया उपसंप्रदाया तेषां सर्वासां वर्णनम् अस्मिन् एव आगमे अस्ति। दृष्टिवादस्य 5 भेदाः मुख्यरूपेण ग्रन्थस्य 5 भेदाः वर्तमान काले समुपलब्धाः ये षट्खण्डागम कषाय पाहुड इत्यादि प्रभृतयः ग्रन्थाः सन्ति
ते वस्तुतः सन्ति दृष्टिवादस्य अंशः, अंशरूपेण ते मिलन्ति। अत्र पञ्चवेदाः सन्ति। परिकर्म सूत्रं प्रथमानुयोगः पूर्वगतः तथा पंचमम् अस्ति चूलिका। पूर्वगतस्य 14 भेदाः विद्यन्ते। बहु विस्तृत द्वादशंग दृष्टिवादः बहु विस्तृत आगमाः सन्ति। तस्मिन् बहु विविध ज्ञानम् अत्र विविध प्रकारेण उपलभ्यन्ते। दृष्टिवादस्य 14 भेदाः या पूर्वगतस्य उत्पाद पूर्वः, अग्रायणी, वीर प्रवादः, अस्ति नास्ति प्रवादः, ज्ञान प्रवादः, आत्म प्रवादः, कर्म प्रवादः, प्रत्याख्याना, विद्यानुवादः, कल्याण प्रवादः, प्राणावाया, क्रिया विशाला, लोक बिंदु सारश्च। तस्य परिचयोऽपि मया अस्मिन् शोधपत्रे मया प्रदत्तं, किन्तु इदानीं समयस्य अवकाशः इति नास्ति, बहु समय अवकाशः नास्ति। अतः इत्युक्त्वा अहं विरमामि यत् सकल द्वादशाङ्गस्य पदसङ्ख्या 1 1 2 8 3 5 8 0 0 5 इति अस्ति। धन्यवादः।